जयन्तागुणागोक्ताय शुद्धज्ञानैकमूर्तये निर्मलाय दक्षिणा दक्षिणामूर्तये नमः ृणविग्रहां तृणयनां माणिक्यमौलिस्पुर तारानायकशेखरां स्थितमुहि मा बीन वक्षोरुहाणिभ्याम् अलिपूर्ण रत्नशकम् रक्तोद्बलं बिब्रती सौम्यां रत्नगढस्थ रक्तचरणम्

ीविद्यां शान्तमूर्तिं सकल सुरनुदां सर्वसंवत्प्रदात्री सगुमभिलेवनां मलिग सुम्बि कस्तूरिकां समन्त अशि च रसाभपाशाङ्कुशाम् अशेष जन मोहिनी अरुण माल्यभूषां परां जबवदौ मरेतम् ब्रह्म आनन्दं परमसुगतं केवलं ज्ञानमूर्तिं द्वन्द्वादिदं गगनसदृशं तत्त्वमस्यादि एகம் वित्यं विमलअसलम सर्वदी साक्षी भूदं बावादीदं त्रिगुनरहितं सद्गुर untं नमामि तुमेव माता च पिता तुमेव तुमेव बन्धु स सखा तुमेव तुमेव विद्या त्रविनं तुमेव मेव सर्वं मम देव त्वमेव सर्वं मम देव जय सद्गुरुनाथ महाराज जय

ದತ್ತ ಜಯಂತಿ ಕೂಡ ಭಾಗ ಹಚ್ಚ ವೆಂಕಟೇಶ್ವರ ನಮ್ಮರ ಭಾಗ ಗೀತಾ ಜಯಂತಿ ದತ್ತ ಜಯಂತಿ ಕೂಡ ಜಯಂತಿ